street. குருபியோ நக அனைவருக்கும் நமஸ்காரம் இன்று விசேஷ சுக்கரவார பிரதோஷம் ஆடிவள்ளியுடன் இணைந்த பிரதோஷ நாள் இந்த தினத்தில் செய்யும் சிவ வழிபாடு சக்கல தோஷங்களையும் போக்கி சுபிக்ஷத்தை தரவல்லது இந்த தினத்தில் நாம் ஸ்ரீ ஆதிசங்கரர் இயற்றி சக்தி வாய்ந்த ஸ்ரீ உமாமகேஸ்வரர் ஸ்தோத்திரம் பாராயணம் செய்யலாம் இது மந்திர அதிர்வுகள் நிறைந்த அற்புதமான ஸ்தோத்திரம் இதை தினமுமே சொல்லலாம் இந்த நன்னாளில் சொல்ல பலன் அதிகம் ஆடிவள்ளியும் பிரதோஷமும் இணைந்து இந்த தினத்தில் சொல்வதால் திருமணமாகாத ஆண்கள் பெண்களுக்கு துணை அமைவர் திருமணமான தம்பதிகள் அதிகரிக்கும் நீண்டார்கள் மற்றும் பிரதோஷத்தில் உள்ள பிரதோஷ்ராஷ்டமும் சேர்த்து பாராயணம் செய்யலாம் பிரதோஷத்தில் சிவபெருமானை வணங்கி இந்த ஸ்தோத்திரத்தை சொல்ல சகல தோஷங்களும் தரித்திரமும் விலகும் சகல செல்வங்களையும் அனைத்து அதிர்ஷ்டங்களையும் பெறுவார்கள் அப்படின்னு இந்த ஸ்தோத்திரத்தோட பலஸ்ருதி சொல்றது நம்ம ஸ்தோத்திரத்தை பார்க்கலாம் ஸ்ரீ உமா மகேஸ்வர ஸ்தோத்திரம் ஸ்ரீ நம சிவாபியாம் நவ யௌவனாபியாம் பரஸ்பராஷ்லிஷ்டவபுர்தராபியாம் நகேந்திர கன்யா விஷகேதனாபியாம் நமோ நம சங்கர பார்வதிபியாம் நம சிவாபியாம் நவ யௌவனாபியாம் பரஸ்பராஷ்லிஷ்டவபுர்த नगेन्द्रकन्या वृषकेतनाभ्याम् नमो नमः नमः शिवाभ्याम् सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणे नार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् शिवाभ्यां वृषवाहनाभ्यां विरिञ्चिविष्वेन्द्रिता भूतिपाटीरविलेपनाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्याम् जगत्पतिभ्यां जय विग्रहाभ्यां जम्बारिमुख्यैरभिवन्दिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवां परमौषधाभ्यां पञ्चाक्षरी पञ्जरञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्ति हृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्दराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्याम् अशुभापहाभ्याम् शलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंवृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुकाम्बुजाभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् जटिलन्दराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् विषमीक्षणाभ्यां बिल्वच्छदा मल्लिकदामभृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्कर ते ब्याम् नमः शिवा ब्याम् पशुपालका ब्याम् जगत्रयि रक्षण बद्ध हृद्यं समस्त देवासुर पूजिता ब्याम् नमो नमः शंकर पार्वती ब्याम् नमः शिवा ब्याम् पशुपालका ब्याम् जगत्रयि रक्षण बद्ध हृद्यं समस्त देवासुर पूजिता ब्याम् नमो नमः शंकर पार्वती ्यां स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्याम् भक्त्या पटे द्वादशकं नरोय स सर्व सौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति शतायुरान्ते शिवलोकमेति शतायुरान्ते शिवलोकमेति इति श्री उमामहेश्वरस्तोत्रम् सम्पूर्णम् श्रीगुरुभ्यो नमः う <sus> प्रदोष स्तोत्राष्टकम् श्री नमः सत्यम् ब्रवीमि परलोकहितम् ब्रवीमि सारम् ब्रवीमि उपनिषद् हृदयम् ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारोऽयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशम् समये प्रदोषे येन र्जितम् शिवमपि प्रणमन्ति चान्ये एतत् तथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्म सु नरा दरिद्राः ये वै समये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽ सरोज सरोजपूजा नित्यं प्रवृद्ध दनदान्य कलत्र पुत्र सौभाग्य लोके कैलास नेत्रि जगज्जनित्रीम् गौरीम् निवेश्य कनकाचित रत्नपीठे नृत्यम् विधातुमभि शूलपाणौ शूल पाणौ देवाः प्रदोष समये सर्वे वाग्देवी धृतवल्लकी शतमको वेणुं ददत् पद्मज तालोन्निद्र करो रमा भगवती गेयप्रयोगान्विता प्रयोगान्विता विष्णुः सान्द्र समन्तास्तितास् सेवन्ते तमणु प्रदोषसमये समये मृडाणीपतिं मृडाणीपतिम् गन्धर्व यक्षपत गोरग सिद्ध साध्य गणांश्च येन्ये त्रिलोक निलया सहभूत वर्गाः प्राप्ते प्रदोषसमये समये हर अतः प्रदोषे शिव एव पूज्योतनान्ये हरि पद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथा येष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयोनिन्येन दानाद्यै सुकर्मिभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनि तद्दोष परिहारार्थम् शरणाम् यातु शङ्करम् अतो दारिद्र्यमापन्नः पुत्रस्ते द्विज भामिनि तद्दोष परिहारार्थम् यातु शङ्करम् इति श्रीस्कान्दोक्तम् प्रदोषस्तोत्राष्टकं सम्पूर्णम्